यं विगतो मम भवाद्ययौ हि भूतानां श्रुतौ विस्तरशो मया तत्तः कमलपत्राक्ष माहात्म्यमपि चाव्ययम् एवमेतद्यथात्मत्वम् आत्मानं परमेश्वर द्रष्टुमिच्छामि ते रूपम् ऐश्वरं पुरुषोत्तम मन्यसे यदि तच्छक्यं मया द्रष्टुमिति प्रभो योगेश्वर ततो मे त्वं दर्शयात्मानमव्ययम् श्रीभगवानुवाच पश्य मे पार्थरूपाणि शतशोतसहस्रशः नानाविधानि दिव्यानि नानावर्णाकृतीनि च पश्यादित्यान् वसून् रुद्रान् अश्विनौ मरुतस्तथा बहून्यद्रष्टपूर्वाणि पश्याश्चर्याणि भारत इहैकस्थं जगत्कृष्णं पश्याद्य सचराचरम् मम देहे गुडाकेश यच्चान्यत् द्रष्टुमिच्छसि न तु मां शक्यसे द्रष्टुम् अनेनैव स्वचक्षुषा दिव्यं ददामि ते चक्षुः पश्य मे योगमैश्वरम् सञ्जय उवाच एवमुक्त्वा ततो राजन् महायोगेश्वरो हरिः दर्शयामास पार्थाय परमं रूपमैश्वरम् अनेकवक्त्रनयनम् अनेकाद्भुतदर्शनम् अनेकदिव्याभरणम् दिव्यानेकोद्यतायुधम् दिव्यमाल्याम्बरधरम् दिव्यगन्धानुलेपनम् सर्वाश्चर्यमयम् देवम् अनन्तम् विश्वतोमुखम् दिवि सूर्यसहस्रस्य भवेद्युगपदुत्थिता यदि भासदृशी सा स्यात् भासस्तस्य महात्मनः तत्रैकस्थं जगत्कृष्णं प्रविभक्तमनेकधा अपश्य देवदेवस्य शरीरे पाण्डवस्तदा ततः स विस्मयाविष्टः पृष्ठरोमा धनञ्जयः प्रणम्य शिरसा देवं कृताञ्जलिरभाषत अर्जुन उवाच पश्यामि हेमांस्तव देवदेहे सर्वं तथा भूतविशेषसङ्घान् ब्रह्माणमीशं कमलासनस्थं ऋषीश सर्वानुरगांशदिन्यान् अनेकबाहूधरवक्त्रनेत्रं पश्यामि त्वां सर्वतोऽनन्तरूपं नान्तं न मध्यं न पुनस्तवादिं पश्यामि विश्वेश्वर विश्वरूपा किरीटिनं गदिनं चक्रिणं च तेजोराशिं सर्वतो दीप्तिमन्तं पश्यामि त्वां दुर्निरीक्षं समञ्चात दीर्घानलाकद्युतिमप्रमेयं त्वमक्षरं परमं वेदितव्यं त्वमस्य विश्वस्य परं निधानं त्वमव्ययः शाश्वतधर्मगोप्ता सनातनं पुरुषो मतो मे अनादिमध्यान्तमनन्तवीर्यम् अनन्तबाहुं शशिसूर्यनेत्रं पश्यामि त्वां दिक्बहुलासवक्त्रं स्वतेजसा विश्वमिदं तपन्तं या वा पृथिव्योरिदमन्तरं हि तस्य सर्वाः दृष्ट्वाद्भुतं रूपमिदं तवोग्रं लोकत्रयं द्रव्यहितं महात्मन् अमीहित्वा सुरसङ्गा विशन्ति केचित् पीताः प्राञ्जलयो गृह्णन्ति स्वस्तित्युक्त्वा महर्षि सिद्धसङ्घाः सुवस्ति त्वां स्तुतिभिः पुष्कलाभिः रुद्रादित्या वसवो ये च साध्याः विश्वेऽस्मिनो मरुतश्चोष्मभाष्या गन्धर्वयक्षासुरसिद्धसङ्घाः वीक्षन्ते त्वां विस्मिताश्चैव सर्वे रूपं महन्ते बहुवक्त्रनेत्रं महाबाहो बहुबाहूरुपादं बहूदरं बहुदं शाकराणं दृष्ट्वा लोकाः नभस्पृशं दीप्तमनेकवर्णं
व्यासाननं विश्वविशालनेत्रं दृष्ट्वा हि त्वां प्रव्यथितान्तरात्मा हृदिग्नविन्द्रामि समं च विष्णो रक्षाकरालानि च ते मुखानि दृष्ट्वैव कालानलसन्निभानि दिशो न शानेन लभेत शर्मा प्रसीद देवेश जगन्निवास अमीचत्वां धृतराष्ट्रस्य पुत्राः सर्वे सहैवावन्यपालसङ्गैः भीष्मो द्रोणसूतपुत्रस्तदासौ सभास्मनीयैरपि योधमुख्यैः भक्तानि ते त्वरमाना विशन्ति दंशाकरालानि भयानकानि केचिद्वलग्नादशनान्तरेषु सन्दृश्यन्ते शून्यैरुत्तमाङ्गैः यदा नदीनां बहवो भुवेगाः समुद्रमेवाभिमुखाद्रमन्ति तदा तवामि नरलोकवीराः विशन्ति वक्ष्यान्यविचलन्ति यदा प्रदीप्तं चलनं पतङ्गाः विशन्ति नासाय संवृद्धवेगाः तथैव नासाय विशन्ति लोकाः तवापि वक्त्राणि संवृद्धवेगाः देवीयते प्रथमानस्तमन्तात् लोकान् समग्राणि वदनैज्वलब्धिः तेजो विरापूर्य जगत्समग्रं वासस्तवोग्राः प्रतिपन्ति विष्णो आज्ञायिनी कोपमानुग्ररूपः नमोऽस्तु ते देव वरप्रसीद विज्ञातुमिच्छामि भवत्तमाद्यं न हि प्रजानामि तव प्रवृत्तिं श्रीभगवानुवाच आलोऽस्मि लोकक्षेमप्रवृद्धः लोकास्तमाहस्तुमिह प्रवृद्धः हृदे विद्वानभविष्यन्ति सर्वे एव स्थिताः प्रत्यनिकेषु योधाः तस्मात् त्वमुत्तिष्ठ यतो लभस्व जित्वा शत्रून् राज्यं समृद्धं मय्यैनैते निहताः पूर्वमेव निमित्तमात्रं भव सव्यसाचिन् द्रोणं च भीष्मं च जयप्रदं च कर्णं सदा ज्ञानतिरोधवीनान् मया हतां त्वं जहिमा व्यदिष्टाः युध्यस्वजेताभिरणे सपत्नान् सञ्जय उवाच एतच्छ्रुत्वा वचनं केशवस्य कृताञ्जलिर्वेपमानं किरीटी नमस्कृत्वा भूय एवाह कृष्णं सगद्गदं भीतप्रणम्य अर्जुन उवाच तानि ऋषिकेश तव प्रकीर्त्य जगद्प्रभुश्चक्तिरुरज्यते च रक्षांसि भीतानि दिशो द्रवन्ति सर्वे नमस्यन्ति विदसिद्धसङ्गाः कस्माच्च तेन न मे रक्षमात्मन् गरीयते ब्रह्मणो यादिकल्पे अनन्तदेवेश जगन्निवास त्वमक्षरं सदसत्परं यत् त्वमादिदेवः पुरुषः पुराणः त्वमस्य विश्वस्य परं निदानं वेदासि वेद्यं च परं च नाम त्वया ततं चित्ममनन्तरूपा वायुर्यमोऽग्निर्वरुणस्य शान्तः प्रजापतित्वं प्रपितामहश्च नमो नमस्ते सहस्रकृत्वः पुनश्च भूयोऽपि नमो नमस्ते नमः पुरस्तादपृष्ठदस्ते नमोऽस्तु ते सर्वत एव सर्वा अनन्तवीर्यामितविक्रमत्वं सर्वं समाप्नोति ततोऽपि सर्वः सखेति मत्वा प्रसवं यदुक्तं हे कृष्ण हे यादव हे सखेति मदानता सवेदं मया प्रमादात् प्रणयेन वापि यच्चापहासात्तमसत्कृतोऽसि विहारशय्यासनभोजनेषु